प्रार्थयन्तोय पूर्वं निस्सन्देहं दितिपुरपतो दयशेषार्पणं व्यातन्वाने मुमुचुर्षया सामरा पुष्पवर्षं दिव्यं रूपं तव च तदिदं पश्यतां विश्वभाजा उच्चैरुच्चैरवृतवतीकृत्य विश्वाण्डभाण्डं त्वत्पादाग्रं निजपदगतं पुण्डरीकोद्भवोऽसौ पुण्डितो यैरसि च तवदाद्याजलं विश्वलोकाय हर्षोत्कर्षात् सुबहुनृते भेरं निघ्नन् भुवनमधुरज्ञानवान् भक्तशाली तावद्दैत्या सनुमतिवृते भर्तुरारब्धयुद्धाः देवोपैतैर्भवदनुचरैः सङ्गता भङ्गमापन् कालात्मायं वसति पुरतो यद्वशात् प्रार्थिता स्मः किं वो युद्धैरिति बलिगिरात्तेन पातालमापुः पाशैर्बद्धं पतकपतिना दैत्यमुच्चैरवादी तार्कीकं दिशमपपदं किं विश्वेश्वरोऽसि पादं मूर्धिं प्रणय भगवन् नित्यकम्पं वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नन्तविद्वां गर्भोचित्यैर्विदमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेषु त्रिविजया वासवत्वं च पश्चात् मत्स्यायुज्यं भज च पुनरत्यबलिं तं विप्रैः सन्तानितमखवचः वातालयेश नारायण नारायण गोविन्द श्रीमन्नारायण नारायण गोविन्द नारायण नारायण गोविन्द लक्ष्मी नारायण नारायण गोविन्द नारायण नारायण गोविन्द సత్యనారాయణ నారాయణ గోవింద 32వ దశకము మత్స్యావతారము పురాహయగ్రీవ మహాసురేణ శాంతరాంతోద్యతకాండకల్పే నిద్రోన్ముఖ బ్రహ్మముఖాదృతేషు వేదేష్వదర్శరూపం సత్యవ్రతస్య ద్రమిళాదిభక్తుః కరాంజలౌ స్వంజలితాదస్కరిస్వం అదృష్టమాలనీనః क्षिप्तं जले त्वां चकितं विलोक्य निन्येम्बुपात्रेण मुनिस्वगेहं स्वल्पैरहोभिः कलसीं च कूपं वापीं सरश्चानसिषे विभोर्ध्वं योगप्रभावाद्वदतनैव नीतस्ततस्त्वं मुनिना पयोधिं पृष्ठो मुना कल्पदिदृक्षुमेनं सप्ताहस्वेयवदन्नव्यासी प्राप्ते त्वदुक्ते हनिमानधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपालवारी उद्भूर्णमालशरणं ययो त्वां धरां त्वदादेशकरीव वातां नवरूपिणीमारुरुस्तदा तत्कम्पकं तेषु शतेषु भूयः अम्बुधेराविर्भूर्यहीयान् जुषाकृतिं जनलक्षदीर्घां ददानमुच्चैः सरते त्वां निरीक्षदुषामयस्वदुःख्या तदुद्धशृङ्गे तरणं बबन्धुः आकृष्टनौनौ मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् नारायण नारायण गोविंद नारायण नारायण गोविंद लक्ष्मी नारायण नारायण गोविंद नारायण नारायण गोविंद सत्यनारायण नारायण गोविंद वैवस्वताख्य मनुपुत्र नाभागजाता नाना